नमो नमः। सरल संस्कृत शिक्षणे भवतां स्वागतम्। अधुना वयं गम धातोः लुंग लकार रूपाणि पठामः। गम धातुः गतौ इत्यर्थे अस्ति, इत्युक्ते जाना इति हिन्द्यर्थः, टु गो इति आंग्लार्थः। आयान्तु रूपाणि पश्यामः। गम धातुः अनिट् परस्मैपदम्, अगमत् अगमताम् अगमन्, अगमः अगमतम् अगमत, अगमम् अगमाव अगमाम। अस्माभिः लुङ् लकार रूपाणि पठितानि। सरलतया संस्कृतं पठितुम् अस्माकं www.learntheeasywaysanskrit.in इति जालपुटम् अनुसरन्तु। अन्यानि रूपाणि पठितुम् अस्माकं YouTube चैनल सब्सक्राइब कुर्वन्तु। पुनर्मिलामः। धन्यवादः।